ॐ गणपतये नमः। श्रीगणपति अष्टोत्तरशतनामस्तोत्रम् अथ ध्यानम्। ॐ लम्बोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रम् उद्यद्दिवाकरनिभोज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। अथ स्तोत्रम्। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो धूर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्तः पुरुषो गजकर्णकः चित्रांगः श्यामदशनो बालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा सामबृहतः कुलाचलांसो व्योमनाभिः कल्पद्रुमवनालयः निम्ननाभिः स्थूलकुक्षि पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूलीकान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावह कामिनी कामना काम मालिनी केलिलालितः अमोघसिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मकाक्षी कर्मकर्ता कर्माकरं फलप्रदः कमण्डलूधरः कल्पः कपर्दी कटिसूत्रभृता कारुण्यदेह कपिलो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दः परानन्दो धनदो धरणीधरः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोगे दाता चैव महामनाः वरेण्यो वामदेवश्च वन्ध्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभुक् स्वतन्त्रः सत्यसङ्कल्पः तथा सौभाग्यवर्धनः कीर्तिदः शोकहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् कामरूपः कामगतिर्द्विरदो द्विपरक्षकः क्षेत्राधिपः क्षमा भरत लयस्थो लड्डुकप्रियः प्रतिवादी मुखस्तंभौ दुष्टचित्तप्रसादनः भगवान् भक्तिसुलभौ याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराज्यस्य धीमतः शतमस्तोत्रं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम्नामाकृष्य मया प्रोक्तं मनोहरं ब्राह्मे मूर्हूते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराज्यः प्रसीदति। इति श्रीगणेशपुराणे उपासनाखण्डे श्रीगणपत्यष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।